नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषशास्त्रे चतुर्ग्रहयोगनिरूपणमेव अहमत्र करोमि। अत्र चतुर्ग्रहे आगताः ग्रहाः द्वौ शुभग्रहौ द्वौ पापग्रहौ च स्तः। अत्र शुभग्रहयोः मध्ये बुधः गुरुश्च आगच्छतः, पापग्रहयोः मध्ये च कुजः शनिश्च आविर्भवतः। अत्र चतुर्णां ग्रहाणां योगे जातः नरः कीदृशः भवति इति कल्याणवर्मा सविस्तरं स्वग्रन्थे विशदीकरोति। प्रथमतः भवन्तः सर्वे श्लोकम् इमं पठन्तु। शूरो विद्वान् वाग्मी धनरहित सत्यशौचसम्पन्नः वादी द्वन्द्वसहिष्णुर्मतिमान् सहितेर्बुधारगुरुसौर्यैः। अतः श्लोकस्य अस्य व्याख्यानमपि अहं करोमि। अत्र योगेस्मिन् जातः नरः शूरः भवति, सः शौर्ययुक्तः अत्यन्तं पराक्रमी भवति इत्यर्थः। पुनः सः नरः विद्वान् भवति। अत्र विद्वान् इत्यस्य पण्डितः इत्यर्थः। सः स्वस्य पाण्डित्येन सः सभायां शोभते। पुनः सः वाग्मी भवति, सः वाक्पटुः भवति इत्यर्थः। पुनः सः धनरहितः भवति, सः धनेन रहितः भवति, सः धनहीनः भवति। पुनः सः सत्यशौचसम्पन्नः भवति, सः सत्येन शौचेन च सम्पन्नः भवति इत्यर्थः। सः सत्यरतः शुचित्वेन च सम्पन्नः भवति। पुनः सः वादी भवति, वादयते इति वादी, तस्य वाक्पटुत्वेन सः सदसि शोभते इत्यर्थः। पुनः सः द्वन्द्वसहिष्णुः भवति, सः सुखदुःखादीन् सोढुं शक्तः भवति इत्यर्थः। सः सुखे च दुःखे च समक्रियरूपेण एव अस्य स्वजीवितं नेतुं शक्यते इत्यर्थः। अतः दुःखविषये सः अत्यन्तं दुःखी भूत्वा अथवा सुखविषये अत्यन्तं सन्तुष्टो भूत्वा सः न चरति इत्यर्थः। पुनः सः मतिमान् भवति, सः बुद्धिमान् भवति। मतिः अस्य अस्ति इति मतिमान्, सः बुद्धिमान् भवति। अत्र श्लोकेस्मिन् समीचीनरीत्या एव कल्याणवर्मणा फलमत्र निर्दिष्टः अस्ति। धन्यवादः।